परमेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ಓಂ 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 ಅಧುನಾ ಅತ್ರೈವ ಅಷ್ಟು ದೂರ ಕ್ಯಾಚ್ ಮಾಡ್ತದೆ ಅಸ್ತು नो चेत् इतोपि समीपे शक्यते अपेक्षितं चेत् आयतु आयतु प्रथममन्त्रे एकोनशततमभाष्यभागे प्रजापतेः पुरुषत्वमिति पठनीयम् अतः सोऽपि पठितः औषधि इति अभूत्। शततमभाष्यभागः पठनीयः एवं किल? ಅದು ಓದಿದ್ದೀವಲ್ಲಪ್ಪ. ಔಷಧ ಆಯಿತು, ಔಷಧ ಓಕೆ. ಸಚ ಪ್ರಜಾಪತಿ ಅತಿಕ್ರಾಂತ ಜನ್ಮನಿ ಸಮ್ಯಕ್ ಕರ್ಮ ಜ್ಞಾನ ಭಾವನಾ ಅನುಷ್ಠಾನೈ. ಸಮ್ಯಕ್ ಕರ್ಮ ಜ್ಞಾನ ಭಾವನಾ. ಸಿ ಜ್ಞಾನ ಭಾವನಾ ಇತಿ ಜ್ಞಾನ ಆದೌ ಜ್ಞಾನಂ ಪ್ರಾಪ್ಯ ತಸ್ಯೈವ ಭಾವನಾ. ಜ್ಞಾನಂ ಭಾವನಾ ಚ ಇತಿ ಅಲ್ಲ, ಜ್ಞಾನಸ್ಯೈವ ಭಾವನಾ. ಭಾವನಾ ಅನುಷ್ಠಾನೈಃ ಸಾಧಕಾವಸ್ಥಾಯಾಂ ಯತ್ ಯತ್ ಇತ್ಯುಕ್ತೆ ಯಸ್ಮಾತ್ ಕರ್ಮಜ್ಞಾನ ಭಾವನಾನುಷ್ಠಾನೈಃ ಪ್ರಜಾಪತಿತ್ವಂ ಪ್ರತಿಪಿತ್ಸೂನಾಂ ಪೂರ್ವಃ. ಸಿ ಕರ್ಮಜ್ಞಾನ ಅನುಷ್ಠಾನೈಃ ಪ್ರಜಾಪತಿತ್ವಂ ಪ್ರತಿಪಿತ್ಸು ಇತ್ಯುಕ್ತೆ ಪ್ರತಿಪತ್ತುಂ ಇಚ್ಛುಃ. ಪ್ರತಿಪತ್ತುಂ ಇಚ್ಛುಃ प्रतिपित्सु. प्रतिपादयितुम् इच्छुः प्रतिपिपादयिषुः. प्रतिपिपादयिषा प्रतिपित्सा. प्रतिपिपादयिषा प्रतिपादयितुमिच्छा. ಇದು ಪ್ರತಿಪಿತ್ಸು ಅಂದರೆ ಪ್ರತಿಪತ್ತುಂ ಪತ್ತುಂ ಇಚ್ಛುಃ. ಸೊ ಪ್ರಜಾಪತಿತ್ವ ಪ್ರಾಪ್ತಿಮಿಚ್ಛುಃ. ಇಚ್ಛೂನಾಂ ಮಧ್ಯೆ ಪ್ರಥಮಃ. सः इच्छूनां मध्ये पूर्वः इत्युक्ते प्रथमः. इच्छूनां मध्ये अयं पूर्वः प्रथमः सन् किं करोति? अस्मात् सर्वस्मात् औषत्. अस्मात् सर्वस्मात् इत्युक्ते प्रजापतित्वप्राप्ति प्रजापतित्वप्रतिपित्सु समुदायात् सर्वस्मात्. समुदायमित्युक्ते अन्ये ये अपि प्रतिपत्तुमिच्छन्ति तेभ्यः तेभ्यः सर्वस्मात् आदौ औषत्. औषत् इत्युक्ते उषदाहे इति अत्र नोक्तम्. उषदाहे इति कुत्र वक्तव्यम्? उषदाहे इति उषदाहे इति लिखः कुत्रचिदपि लिखः, मयापि न लेखितव्यमासीत्. ಎಲ್ಲಿದೆ ಅಪ್ಪ? ಅತ್ರ ಅಸ್ತಿ. ಗಣಂ ವದಾಮಿ. ಪ್ರಥಮಗಣಮಿತಿ ಭಾತಿ. ಕೈಲಾಸಾಶ್ರಮೇವ ಉಕ್ತಂ. ಉಹಿರ್ವ್ಯರಲವ ಶೇಷ ಉಷದಾಹೇ ಪ್ರಥಮಗಣ ಏವ ಪರಸ್ಮೈಪದಿ. ಓಷತಿ ಪ್ರಥಮಗಣ ಪರಸ್ಪತಿ ಉಷದಾಹೇ. ಅತ್ರೈವ ಭಾಷ್ಯ ಲೇಖನೀಯಂ ಅಥವಾ ಅನ್ವಯೇ वा? आदौ मंत्रं पठन्ति खलु, अत एव अन्वये वक्ष्यामि. अन्वये लिखामि. अहं तु तथैव करिष्ये. अन्वये उषदाहे इति प्रथमगण परस्मैपद. तावदेव. अस्तु. ओषति भवति तस्य रूपम्. तस्य रूपम् उष ओषति. अस्तु. अनन्तरं ओषति कुत्र? औषत् इति अधहत् भूतकालिकरूपं लङ् रूपं
सो किम् अदहत् आसङ्गाज्ञानलक्षणान् सर्वान् पाप्मनः तत्र पाप्मनः इति शब्दं मन्त्रे अस्ति पाप्मनः इति द्वितीय बहुवचनं पापानि अदहत् दग्धवान् पापानि कानि कथं जातानि इत्युक्ते आसङ्ग अज्ञानलक्षणान् विषयेन्द्रियेषु आसक्तिः अज्ञानञ्च अज्ञानमित्युक्ते अनुपासनं विषयेषु आसक्तिः एका उपासनाराहित्यं द्वितीया अज्ञानमित्यत्र अज्ञानलक्षणान् सर्वान् पाप्मनः प्रजापतित्वप्रतिबन्धकारणभूतान् अत्र पश्य अज्ञानमित्युक्ते आनन्दगिरिभिः किमप्युक्तम् अज्ञानलक्षणमित्युक्ते न केवलम् अज्ञानं किन्तु अनुपासनम् इति उपासनाराहित्यम् इति वक्तव्यम् एवं किल अज्ञानम् अनुपासनम् इति वक्तव्यम् ಅಂದ್ರೆ उपासनाराहित्यम् सो प्रजापति आसंग इंद्रियेषु इंद्रियाणां विषयेषु आसक्तिः अज्ञानमित्युक्ते अनुपासनम् उपासनेन अत्र इंद्रियनिग्रहेण विषयासक्तिर्नश्यति उपासनेन देहेन्द्रियादिषु यत् वैयक्तिक अभिमानमस्ति वैयक्तिक अभिमानं त्यक्त्वा समष्टि अभिमानं जायते अत्र पश्य ज्ञाने किं भवति ज्ञाने विषयासक्तित्यागेन अंतःकरणनिग्रहं भवति इन्द्रियमनसां निग्रहो भवति ज्ञानेन अध्यासः नश्यति उपासनेन अध्यासो न नश्यति वैयक्तिक अभिमानं परित्यज्य समष्टि अभिमानं प्राप्नोति अत्र पश्य वैयक्तिक अभिमानमपि किञ्चित् भवति पूर्णतया न शक्यते त्यक्तुं वैयक्तिक अभिमानं परित्यज्य समष्टि अभिमानं करोति समष्टि अभिमाने अपि किञ्चिदिव वैयक्तिकं भवत्येव किन्तु ज्ञाने व्यष्टि वा समष्टि वा उभयोरपि अध्यासं त्यक्त्वा चिन्मात्रस्वरूपे तिष्ठति अयं भेदः अत्र विचारत्वात् वेदान्तज्ञाने वेदान्तज्ञानस्य विचारात्मकत्वात् अध्यासो नश्यति तत्र ज्ञानम् उपासनात्मकम् उपासनं नाम किं वैयक्तिक अभिमानं परित्यज्य समष्ट्यात्मना अभिमानस्य जननं समष्ट्यात्मना समष्टिहिरण्यगर्भस्य सर्वेषाम् इन्द्रियाणां सर्वेषां मनसां विशेष अभिमानजननं विशेष अभिमानं कथं जायते मनसः असकृत् चिन्तनेन पुनः चिन्तनेन तादृश अभिमानं जायते हिरण्यगर्भस्य अभिमानं करोति तेन किं भवति अल्पाभिमानदोषः नश्यति विशेषाभिमानः समष्टि अभिमानः व्यापक अभिमानः जायते किन्तु वेदान्ते व्यापक अभिमानं वा अल्पाभिमानं अय्यो लो बैटरी इति ब्रूते तगल्तीय ಇದಪ್ಪ ವೈಟ್ ರೈಟ್ ಸೈಡ್ದು ಕೊಟ್ಟಿದ್ದೀಯ ರೈಟ್ ಸೈಡ್ದು ಹೇಳಿದೆ ಅಲ್ಲಿ ರೈಟ್ ಸೈಡ್ದು ಓಕೆ ತುಂಬ ಇತ್ತೆ ಚಾರ್ಜು ಆವಾಗಲಷ್ಟೇ ಹೋಯ್ತಾ ಆಯಿತು ಅಲ್ಪಾಭಿಮಾನಂ ಅಂದರೆ ಏಕಸ್ಮಿನ್ ದೇಹೆ ಏಕದೇಹೇಂದ್ರಿಯ ವಿಷಯೇಷು ಅಭಿಮಾನಂ ಪರಿತ್ಯಜ್ಯ ಅಥವಾ ಎಟ್ಲೀಸ್ಟ್ ನ್ಯೂನೀಕೃತ್ಯ ವಿಶೇಷ ಅಭಿಮಾನಂ ಕರೋತಿ ತತ್ರ ಸಮಷ್ಟಿ ಅಭಿಮಾನಂ ವಾ ವ್ಯಷ್ಟಿ ಅಭಿಮಾನಂ ವಾ ಅಂತಃಕರಣ ಅಧ್ಯಾಸ ಏವ ಉಭಯತ್ರಾಪಿ ಅಂತಃಕರಣಸ್ಯ ಆತ್ಮ ಅಂತಃಕರಣಮಹಂ ಇತಿ ಅಂತಃಕರಣಧರ್ಮಾನ್ ಆತ್ಮನಿ ಅಧ್ಯಸ್ಯತಿ ಆತ್ಮಾನಂ ಕರ್ತಾರಂ ಭೋಕ್ತಾರಂ ಪಶ್ಯತಿ वेदान्ते तत् कर्तृत्व भोक्तृत्वं त्यज्यते अध्यास एव विनश्यति आत्मानं स्वतःसिद्ध चैतन्यात्मकं तस्मिन् आत्मा अध्यासः देहेन्द्रियादीनाम् अध्यासो विनश्यति तत् ज्ञान उपासनयोरयं भेदः अस्तु
अत एव पाप्मनः पाप्मानमेव दहति किन्तु अज्ञानं न दहति। पश्य, अत्र आसङ्गज्ञानलक्षणान् सर्वान् पाप्मनः, अत्र अज्ञानमपि पाप्मा एव वदति। आसक्तिः विषयेषु आसक्तिः पापमेव, वैयक्तिक अभिमानमपि पापः एव। समष्टि अभिमाने हिरण्यगर्भे पापो नास्ति, शुद्धः। एवं पाप्मनः प्रजापतित्व प्रतिबन्धकारणभूतान्, प्रजापतित्व प्राप्तये यो प्रतिबन्धः तस्य कारणभूतं। प्रतिबन्धस्तु वैयक्तिकभावम्, अन्ते समष्टिभावः न प्राप्तः, तस्य कारणं किम्? एतानि कारणानि, एतान् कारणान् औषत् अदहत्, सर्वस्मात् पूर्वम् अदहत्। पूर्वमित्युक्ते प्रथमः सन्, अर्लियर् देन् अदर्स्, अन्येभ्यः पूर्वम् अदहत्। प्रथमः इति उक्तं खलु, पूर्वः इत्युक्ते प्रथमः, प्रथमः सन् अन्येभ्यः पूर्वम् अदहत्। यस्मात् एवं तस्मात् पुरुषः। पुरुषः, पुरु इत्युक्ते पूर्वं, पूर्वं दहतीति पूर्वम् ओषति, पूर्व ओषति इति पुरुषः। तत्र किञ्चित् भेदो अस्ति। पुरुषः अन्ते पूर्वम् औषधीति पुरुषः इति एवं निष्पादयति। अनन्तरं ज्ञानकर्मभावनानां फलं, यथायं प्रजापतिः ओषित्वा, ओषित्वा इत्युक्ते उषित्वा हेळबेके, उषित्वा इति, उषित्वा पश्य, वसधातोः उषित्वा भवति। वसनिवासे, वसनिवासे इत्यस्य क्तान्तरूपम् उषित्वा इति उषधातु अस्ति, अत एव ओषित्वा ओषित्वा। सो यथा अयं प्रजापतिः ओषित्वा प्रतिबन्धकान् पाप्मनः, पाप्मा इति पुंलिङ्गशब्दः, अत एव प्रतिबन्धकान् इति ब्रूते पाप्मनः शब्दस्य विशेषणं। तो प्रतिबन्धकभूतान् पाप्मनः सर्वानपि ओषित्वा किं करोति? पुरुषः प्रजापतिरभवत्, पुरुषः अभवत्। पुरुषः इत्युक्ते प्रजापतिरभवत्। यथायं प्रजापतिः ओषित्वा प्रतिबन्धकान् पाप्मनः सर्वान् पुरुषः अथवा प्रजापतिरभवत्। पुरुषः इत्युक्ते व्यापकः इति, व्यापकप्रजापतिरभवत्, व्यापकप्रजापतिरभवत्। एवं अन्योपि मीन्स् अन्येपि साधकाः अस्मादृशाः। अत्र भेदं पश्य, यो ऋषिरासीत् सर्वेपि ऋषिणः भवितुं शक्नुवन्ति अस्मत् सम्प्रदाये। तत्र तु प्रवादी एकः एव भवति, अन्ये प्रवादिना उक्तम् अङ्गीकार्यं। स्वयं साक्षात् ईश्वरात् प्रेरणाम्, ईश्वरवाणीं प्राप्तुं न शक्नोति। अत एव तत्र सेंट्रलैजेशन् अस्ति, पवर् अस्ति। ते मन्यन्ते तेषां मतसमाजे एव, तेषां मतसमुदाये एव समानता अस्ति, अस्माकमेव असमानता अस्ति इति वदन्ति। पश्य, तेषां पक्षे, तेषां मतसमाजे समानता नाम एकरूपता। समानता इत्युक्ते को अर्थः? सर्वेषाम् ईश्वरप्रवादी भवितुम् अनुमतिरस्ति किम्? ईश्वरप्रवादी भवितुं शक्नोति। ईश्वरः एव अनेकेषु कमपि एकतमम् अन्विष्य, एकतमं निश्चित्य तस्मै उपदिशति। तन्मूलकं समाजः अन्येपि किमुच्यते गृह्णीयुः। किन्तु अत्र सर्वेपि ईश्वरवाणीं प्राप्तुं शक्नुयुः। तत्र उपनिषत्सु दृश्यते। अथवा अंशतः वेदसकाशात्, अंशतः साक्षादपि प्राप्तुं शक्यते, अथवा पूर्णतयापि प्राप्तुं शक्यते। अत एव अस्माकं वेदः सर्वैः पठनीयः इति आग्रहः नासीत्। वेदः सर्वैः पठनीयः इति आग्रहः नास्ति। साक्षात् ईश्वर आराधनयापि प्राप्तुं शक्यते। किन्तु अस्माकं सर्वेषां द्विजेतराणां वेदाध्ययने, वेदसस्वराध्ययने अधिकारो नास्ति इति अधिकारस्य निषेधं दृष्ट्वा ते विशेष आग्रहं कुर्वन्ति। अत्र पश्य, असमानता अस्ति। आदौ समानता नाम का? ब्रूहि। समानता इत्युक्ते सर्वेषाम् एकरूपता, सर्वेपि सममेव कार्यं, सममित्युक्ते एकं,
सर्वेपि एकमेव कार्यं कुर्युः। ఈక్వాలిటీ నా, ఏకరూపత, యూనిఫార్మిటీ, సమరూపత ते इच्छन्ति। अस्माकं तु भेदो अस्ति, किन्तु सर्वेषाम् अधिकारो अस्ति। एतत् ते अपि न वदन्ति, ते तु अस्मान् निन्दन्ति, किन्तु अस्मदीयाः जानीयुः। अस्मदीयाः यथा ते सर्वेपि एकमेव कार्यं कुर्युः, वयमपि एकमेव कार्यं कुर्मः, तदैव समानता। तत्र समानता नास्ति, एकरूपता अस्ति। एकरूपता, सर्वैरपि एकमेव ज्ञातव्यम्, अन्यथा न ज्ञातव्यम्। ते समानता नाम्ना एकरूपतां ब्रुवन्ति। अस्माकम् एकरूपता नास्ति तावदेव, किन्तु अस्माकमेव सर्वेषाम् अवकाशो अस्ति, सर्वेषां भगवत्प्राप्तेरवकाशो अस्ति। एतत् अस्मदीयाः एव न वदन्ति। कदा वक्तुं शक्नुवन्ति? तुलनायां कृतायामेव अयं सूक्ष्मभेदः ज्ञायते, अस्मत् हिन्दुभ्यः वक्तुं शक्यते। यूनिफार्मिटी दे अड्वकेट्, एकरूपता, ते एकरूपतां समानतां मन्यन्ते। अस्माकं यद्यपि एकरूपता नास्ति, तथापि ईश्वरवाणी, ईश्वरप्रेरणा प्राप्तुं शक्यते। साक्षादेव स्त्रीशूद्राणाम् अधिकारो नास्ति इति। स्त्रीषु बहवः सिद्धस्त्रियः सन्ति, सिद्धाः सन्ति, शूद्रेषु अपि सन्ति, साक्षात् भक्ताः सन्ति, साक्षात् ईश्वरवाणीम्, ईश्वरप्रेरणां प्राप्तवन्तः, ईश्वरदर्शनमपि प्राप्तवन्तः। किम् अस्माभिः हिन्दूधर्मे यदि शूद्रः ईश्वरभक्तो भवति, ईश्वरदर्शनं करोति, अथवा स्त्री वा करोति चेत् नो, ईश्वरदर्शनं न कर्तुं शक्यते, कृतं चेदपि तव नरकमेव प्राप्यते इति उक्तं किम् अस्माभिः? नास्ति। केवलश्रद्धाभक्त्या ईश्वरदर्शनं वा, ईश्वरप्रेरणां वा, ईश्वर उपदेशं वा साक्षात् प्राप्तुं शक्यते। वेदाध्ययनेन विनापि साक्षात् कर्तुं शक्यते। कुतः? साधनान्तरमस्ति। हिन्दूधर्मस्तु साधनरूपः धर्मः भवति, न तु डाग्मा। धर्मडाग्मयोः को भेदः? डाग्मा इति विश्वासः, धर्म इति साधनम्। अत एव शूद्राणां यद्यपि वेदाध्ययनं न कुर्वन्ति, वेदोक्तकर्माणि नाचरन्ति, तदापि श्रद्धाभक्तिम् आचरन्ति चेत् तत् श्रद्धाभक्तिसेवा तान्येव साधनानि भूत्वा साक्षात् ईश्वरप्रेरणा प्राप्तुं शक्यते। अत एव सेवादिकं साधनं भवति। सेवादिकं साधनं, श्रद्धापि साधनं, भक्तिरपि साधनं, सेवापि साधनं, समर्पणमपि साधनम्। अत्र डाग्मा नास्ति। डाग्मा कुत्र? सेवायां डाग्मा कुत्र अस्ति? श्रद्धायां डाग्मा कुत्र अस्ति? श्रद्धायामिति हृदयगतगुण एव श्रद्धा। श्रद्धा नाम हृदयगत सात्विकभावः, तावदेव। कस्मिन् विश्वस्यति? कस्मिन् विषयविशेषे? तत्र विषयविशेषे आग्रहो नास्ति। यः कश्चन विषयः परमात्मत्वेन चिन्तयति चेत् परमात्मा भवत्येव, येन केनापि रूपेण। पश्य, अस्माकम् ईश्वरः मूर्तिं स्थापयित्वा मूर्तिं मां मन्यस्व इति ईश्वरो ब्रूते। मूर्तिं मां मन्यस्व, मूर्तौ मम चिन्तनं कुरु, मम भावनां कुरु। तेन यत्र भावनां करोषि तत्र अहं तात्कालिकतया तत्र आंशिकत्वेन तात्कालिकत्वेन तत्र अहं स्थिरो भूत्वा, तत्र अहं स्थित्वा आंशिकमिति किमर्थमुच्यते? आंशिकमिति किमर्थमुच्यते चेत् सर्वव्यापकः ईश्वरः सर्वव्यापकः तिष्ठन् सर्वव्यापकत्वं न जहाति, सर्वव्यापकत्वम् अजहन् अत्र एकस्मिन् विग्रहे आवाहितो भवति, स्थिरो भवति। आवाहितः स्थिरश्च भवति। आंशिकः इति किमर्थमुच्यते? तत्रापि अन्यत् कारणम्। आंशिक इत्युक्ते किमर्थं?
भक्तस्य आराधनाय यावदपेक्षितं तावत् तत्र तिष्ठति। विग्रहे मूर्तौ आराधनार्थं यावदपेक्षितं तावत् तिष्ठति। नो आराधना उपयोगी, आराधनानुकूलत्वेन तत्र स्थित्वा सृष्टिस्थितिलयं न करोति। तदेव उच्यते, तत्र स्थित्वा सृष्टिस्थितिलयं न करोति, किन्तु आराधना अनुकूलत्वाय फलदानमपि अनुग्रहं करोति, दर्शनमपि ददाति, दर्शनं करोति, अनुग्रहं करोति। अत एव आराधनसौलभ्याय तत्र स्थितः सन् तव आराधनं गृह्णाति, तवापि अनुग्रहं करोति। आराधनं गृह्णाति, अनुग्रहं करोति। ईश्वरसान्निध्यस्य अनुभवः तत्र जायते। तावदर्थं तावत् प्रयोजनाय तत्र तिष्ठति, तावत् प्रयोजनाय तत्र तिष्ठति। तात्कालिकं किमर्थमुच्यते? तात्कालिकं किमर्थमुच्यते चेत् विग्रहध्वंसे अपि न नश्यति, विग्रहध्वंसे अपि न नश्यति। विग्रहध्वंसे जाते पुनरपि विग्रहं संस्थाप्य आवाहितं कृत्वा पुनरपि आयाति। ते मन्यन्ते विग्रह एव भगवान् इति भवान् मन्यन्ते, अत एव वयं विग्रहस्य ध्वंसं कुर्मः। ध्वस्ते सति विग्रहे भगवान् नष्टः एवं मन्यन्ते। भगवान् विग्रह एव इति अस्माभिर्नोक्तं। तत्र बैबल् ग्रन्थे सः गाड् एवं वदति, मदर्थं मत्पूजनाय, मच्चिन्तनाय, मदाराधनाय विग्रहं मा स्थापय, विग्रहे मां न पूजय। अस्मत् ईश्वरो ब्रूते, मदर्थं मत्पूजार्थं विग्रहं स्थापय, तत्र माम् आवाहय, अहं तत्र आगत्य स्थिरो भवामि, तिष्ठामि तत्र। आवाहितो भव, स्थिरो भव, अस्मत् यावदाराधनं करोमि तावत् स्थिरो भव। अनन्तरं यथास्थानं प्रतिष्ठापयामि इत्युक्ते यथास्थानं सर्वव्यापकं, यथास्थानम् इत्युक्ते सर्वव्यापकः, सर्वव्यापको गच्छति। सर्वव्यापकः ईश्वरः एकत्र आगत्य आराधनस्य स्वीकाराय, भक्तानां सान्निध्यत्व अनुभवाय, सान्निध्य अनुभवाय आराधनस्य किमुच्यते करणाय, आराधनं स्वीकृत्य फलं च ददाति, अनुग्रहं च करोति। एतदर्थं तत्र आवाह्य क्रियते, एवं मम आवाहनं कुरु, अहं तु सर्वव्यापकः भवामीति तत्रापि आगमिष्यामि, सर्वव्यापकः भवामि इति तत्रापि आगच्छामि, आंशिकरूपेण आगच्छामि। आंशिकः किमर्थः? सर्वव्यापकं न त्यजामि, सर्वव्यापकतां न त्यक्त्वा अत्र आगच्छामि, अत एव आंशिकः उच्यते। आंशिक इत्युक्ते तत्र अंशः अत्र अंशः तिष्ठति इति नार्थः। सर्वव्यापकः अंशः तिष्ठति, अत्र अंशः तिष्ठति इति नार्थः। अंशः इति विशेषार्थे उच्यते। अंशः इत्येव अर्थः, सर्वव्यापकत्वम् अपरित्यज्य अत्र विशेषतया तव अनुभवाय आयाति, आराधनस्वीकाराय आयाति। तात्कालिकमपि किमर्थमुच्यते? विग्रहे ध्वंसिते अपि तत्रैव विलीनाति, पुनः विग्रहे आवाहिते सति पुनरपि आयाति। एतदर्थे तात्कालिकमुच्यते। विग्रहध्वंसेन तस्य ध्वंसो न भवति, विग्रहस्य ध्वंसेन तस्य ध्वंसो न भवति। साधकभेदात् न, भावनाभेदात् तीव्रता। सान्निध्यभावः दृढो भवति अथवा अदृढो भवति इति तत्र भेदो अस्ति। भावनाभेदस्तु यत्र कुत्रापि भवति, भावनाभेदस्तु तारतम्यं भवत्येव, कस्यचित् अधिकं कस्यचित् न्यूनं भवत्येव। तेषां गाड् मदर्थं विग्रहं मा स्थापय, कुतः विग्रहे अहं न तिष्ठामि, त्वया आवाहिते सत्यपि अहं नागच्छामि इति मन्यते। कुतः इत्युक्ते सः सर्वव्यापको न भवति इति आगन्तुं न शक्नोति। पश्य, सर्वव्यापकत्व अभावादेव गाड् अथवा अल्ला सर्वव्यापको न भवति, अभिन्ननिमित्त उपादानकारणं न भवति, केवलनिमित्तकारणम् उपादानकारणं न भवति। केवलनिमित्तकारणं कारणात् कार्यम् उत्पाद्यते चेत् कार्ये न तिष्ठति। कार्ये कस्तिष्ठति? अनुगततया। कार्ये
अन्विततया अनुगततया उपादानकारणं तिष्ठति। यस्य कस्यापि लौकिकं पश्य, मृत्तिका घटे किमर्थं तिष्ठति? कुलालः मृत्तिकया घटं करोति। घटे घटस्य उत्पत्तेरनन्तरं कस्यचन पुनरपि स्टार्ट् कर्तव्यम्। ओके, घटस्य उत्पत्तेरनन्तरं घटः अन्यत्र नेतुं शक्यते। तस्य क्रेता वनु पर्चेसस्, क्रेता तं क्रीत्वा स्वगृहं नयति। तर्हि घटस्य आधारत्वेन कस् तिष्ठति? उपादानकारणं वा निमित्तकारणं वा? निमित्तकारणं न तिष्ठति। कुलालः केवलनिमित्तकारणं न उपादानकारणं। किन्तु जगतः निमित्तकारणम् उपादानकारणम् उभयमपि एक एव। परमात्मैव तत् कथं? दृष्टान्तः कथं? नर्तकी नृत्यभङ्ग्यः भङ्गिमाः नर्तकी स्वकीयनृत्यभङ्गिषु विविधनृत्यभङ्गिषु नर्तकी स्वयं तिष्ठति। नर्तकी निमित्तकारणं, नर्तकी उपादानकारणं च उभयमपि। एवमेव जगतः निमित्तकारणम् उपादानकारणम् उभयमपि परमात्मैव इति हेतोः परमात्मा यत्र यत्र परमात्मनः कार्यं भवति तत्र स्वयं तिष्ठति। इत्युक्ते कार्यं परमात्मन्येव तिष्ठति। अत एव परमात्मा कार्येषु सर्वेषु अनुगतो भवति, सर्वव्यापको भवति। यदा सर्वकार्येषु तिष्ठति, एकस्मिन् कार्ये विशेषरूपेण स्थातुं न शक्नोति। किं पश्य, यदा नर्तकी सर्वभङ्गिषु वर्तते, सर्वभङ्गिषु स्वयं प्रविशति इत्युक्ते वर्तते इत्येव अर्थः। वर्तते इति शब्दस्य स्पष्टार्थं प्रविशति इत्युच्यते। सो सर्वभङ्गिषु स्वयम् अनुगता भवति। सर्वभङ्गिषु भवति चेत् कस्याञ्चित् भङ्ग्यां विशेषतया प्रवेष्टुं न शक्यते। किं तदेव उच्यते अस्माभिः। अत ईश्वरः अभिन्ननिमित्त उपादानकारणत्वात् सर्वव्यापको भवति। अत्र भेदः। अभिन्ननिमित्त उपादानकारणत्वात् प्रपञ्चे रागद्वेषादयः शुद्धि अशुद्धयः सन्ति। तर्हि अस्मत् पादाभ्यामपि पादेन अपि किमुच्यते, पादत्राणं न पादार्पणमपि क्रियते। तर्हि ईश्वरोपरि पादं निदधाम। किं पादोपि ईश्वर एव, को दोषः? एवम् अत एव सर्वमित्युक्ते परमात्मा लौकिकव्यावहारिककर्मभिः न अभिभूयते, न संस्पृश्यते। यथा सुवर्णात् आभरणं क्रियते चेत् आभरणे ये दोषाः गुणाः सन्ति सुवर्णे न भवन्ति। सुवर्णः आभरणगतगुणदोषैः अस्पृष्टो भवति, असंस्पृष्टो भवति। आभरणगतगुणदोषैः आभरणं परिमितं भवति, तस्य आदिः भवति, अन्तो भवति, कालपरिच्छेदो भवति। तस्य परिच्छेदो भवति, कालपरिच्छेदः, देशपरिच्छेदः, आकारपरिच्छेदः, गुणपरिच्छेदः इत्यादयो भवन्ति। ते सर्वे गुणाः, आभरणस्य ये गुणाः सन्ति ते सुवर्णे नायान्ति। अत एव व्यवहारे यद्यपि सर्वत्र अनुगतः, किन्तु प्रतीयमानरूपाणां ये गुणाः सन्ति, दोषाः सन्ति, ते गुणदोषाः परमात्मानं न संस्पृशन्ति। अत एव सर्वव्यापके सत्यपि परमात्मा असंसृष्टः, असङ्गो भवति। अयं पश्य, यथा आकाशः सर्वव्यापको भवति, किन्तु आकाशगतधूमादिभिः संस्पृश्यते। किं धूमः भवति? धूमः इत्युक्ते धूमः धूलिधूसरितः यथा भवति। स्थूलपदार्थः यथा वस्त्रं धूलिना संस्पृष्टः सन् मलिनो भवति। वस्त्रं धूलिसंस्पर्शेण, धूमसंस्पर्शेण कृष्णं भवति, मलिनं भवति। किन्तु आकाशः धूमसंस्पर्शेन, धूलिसंस्पर्शेन संस्पृष्टः सन् मलिनं भवति। किं तथा परमात्मा यद्यपि सर्वव्यापकः, तथापि
तेन आकार कार्याणां गुणदोषैः न संस्पृष्टो भवति। अत एव आदौ सर्वव्यापकत्वम् अभिन्ननिमित्तकारणत्वात् सर्वव्यापकत्वम् अस्ति। असङ्गत्वात् तो गुणदोषैः न संसृष्टो भवति। एतद्वयम् आदौ अङ्गीकरणीयं, स्पष्टतया अवगन्तव्यम् अल्लवे। अभिन्ननिमित्त उपादानकारणत्वात् सर्वव्यापकता, सर्वेषु अनुगतो भवति। द्वितीयञ्च असङ्गत्वस्वभावात् कार्यगतगुणैः संस्पृष्टो न भवति, कार्यगतगुणदोषैः। अत एव विग्रहस्य ध्वंसेन परमात्मा ध्वस्तो न भवति। ते मन्यन्ते विग्रहस्य अपमानं कुर्मः, विग्रहस्य ध्वंसं कुर्मः, तव ईश्वरो ध्वस्तो भवति इति मन्यन्ते। इति मूर्खा न चेत् केचित् बुद्धिमन्तो भवन्ति किम्? अत एव ते तैः कदाचित् न विचारितं विग्रहे ध्वस्ते अपि पुनरपि विग्रहमानीय पुनः प्रतिष्ठां कुर्वन्ति। किन्तु मुसल्मानान् न द्विषन्ति। विग्रहध्वंसकाले विरोधं कुर्वन्ति, ध्वंसानन्तरं पुनरपि विग्रहं संस्थाप्य पुनरपि आराधनं कुर्वन्ति। ते मन्यन्ते एते मूर्खाः अन्धविश्वासिनः विग्रहे ध्वंसिते अपि पुनरपि विग्रहं स्थापयन्ति। किन्तु अस्मान् ते मन्यन्ते यदि तव विग्रहमेव भगवान्, विग्रह एव भगवान्, तव भगवान् अस्माभिर्नाशितः, नाशिते सपि किमुच्यते अस्मभ्यं क्रोधं कृत्वा क्रोधाय अस्मान् कुतो न नाशयति, कुतो न मारयन्ति? हैन्दवाः न मारयन्ति। कुतः? विग्रह एव ध्वस्तः, न तु परमात्मा न ध्वस्तः। अत एव ते युष्मान् न मारयन्ति। ते मन्यन्ते अस्मान् कुतो न मारयन्ति, ते नावगच्छन्ति। अय्यो ಎಸ್ ಸಿ ವಿ ಹ್ಯಾವ್ ಡಿಸ್ಟ್ರಾಯ್ಡ್ ಯುವರ್ ವಿಗ್ರಹ, ನೀವು ಇಷ್ಟು ಕೋಪದಿಂದ ನಮ್ಮನ್ನು, ಅಂದರೆ ನಿಮಗೂ ಗೊತ್ತು ಅದು ಭಗವಂತನಲ್ಲ ಎಂದು. ಅಂದರೆ ಭಗವತಃ ಆವಾಹನಂ ಭವತಿ, ಆವಾಹನಸ್ಯ ಆಲಂಬನಂ ಭವತಿ ತತ್ ಅಲ್ಲವೇ? ತೇನ ಈಶ್ವರ ಸಾನ್ನಿಧ್ಯಂ ಅನುಭೂಯತೆ। ಸರ್ವವ್ಯಾಪಕತ್ವಾತ್ ತತ್ರ ಈಶ್ವರಃ ಆವಾಹಿತುಂ ಶಕ್ಯತೆ। ಆರಾಧನೋಪಯೋಗಿ यावदाराधनाय उपयुज्यते सी तत्र पश्य, यावत् अत्र आवाहितो भव स्थिरो भव, यावत् आराधनं तावत् तत्र स्थिरो भव इति मन्त्रे उच्यते। ನೋಡಿ ಎಷ್ಟು ಚೆನ್ನಾಗಿದೆ ನೋಡಿ। ತಾವತ್ ಯಾವದಹಂ ಪೂಜಾಂ ಕರೋಂ ಸಮಾಪಯಾಮಿ ತಾವತ್ ಬಿಂಬೇಸ್ಮಿನ್ ತ್ವಂ ಸನ್ನಿಧಿಂ ಕುರು ಪ್ರೀತೋ ಭವ। ಪ್ರೀತಿಭಾವೇನ ಪ್ರೀತ್ಯಾ ಅತ್ರ ಆಗತ್ಯ ಯಾವದಹಂ ಪೂಜಾಂ ಕರೋಮಿ ತಾವತ್ತತ್ರ ಸನ್ನಿಹಿತೋ ಭವ ಮಮ ಪೂಜಾಂ ಚ ಸ್ವೀಕುರು. ಎಷ್ಟು ಬ್ಯೂಟಿಫುಲ್ ಆಗಿದೆ! ಇದೆಲ್ಲ ನಮ್ಮ ಫಿಲಾಸಫಿ, ಸೊ ಅಂದರೆ ಸರ್ವವ್ಯಾಪಕಃ ಕತ್ರ ಆಯಾತ್, ಸರ್ವವ್ಯಾಪಕಃ ಏವ, ಕಿಂತು ಕ್ವಚಿತ್ ವಿಶೇಷ ಆವಿರ್ಭಾವः ಏವ ಉಚ್ಯತೆ। तत्र नास्ति इति नार्थः, तत्रैव अस्ति। ओके, अत्र पश्य, सर्वव्यापकश्चेत् पुनः आविर्भावः कथं भवति? सर्वव्यापकश्चेत् पुनरपि आविर्भावः कथं भवति? सर्वव्यापकत्वात् पुनरपि आगमनं न भवति, अभिव्यक्तिर्भवति। आगमनम् अन्यत् तत्र अभिव्यक्तिः अन्यत्, अभिव्यक्तिरन्य, आगमनं न भवति। अत्र स्थितः एव, अत्रापि ईश्वरः स्थितः एव। तर्हि अभिव्यक्तिः इति किमर्थम्? अभिव्यक्तिरित्युक्ते आराधनस्वीकरणाय अभिव्यक्तिः, अनुग्रहकरणाय अभिव्यक्तिः, तावदेव। सान्निध्य, अत एव प्रीत्या सन्निधिं कुरु, सान्निध्यं तत्र करोति। प्रीत्या सन्निधिं कुरु इति वाक्यं किमुक्तं पुनरपि ब्रूहि। नो यावत् प्रीति, यावत् पूजावसानम्, अवसानम् इत्युक्ते अन्तः, यावत् पूजावसानम् इत्युक्ते बिम्बेस्मिन् सन्निधिं कुरु। तावत्त्वं यावत् पूजायाः अवसानं भवति, अवसानम् इत्युक्ते अन्तः, यावत् पूजायाः अन्तो भवति तावत्पर्यन्तं त्वमत्र प्रीत्यभावेन सन्निधिं कुरु, मम आराधनं च स्वीकुरु, मां च अनुगृहाण। सन्निधिं कृत्वा स्वामी सर्वजगन्नाथ
तावत् पूजावसानकं यावत् त्वं प्रतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु। एतत् ग्रन्थेषु न दृश्यते, पूजन आवाहनं मुच्यते सर्वत्र सर्वग्रन्थेषु नास्ति, केषुचित् भवेत्, सर्वग्रन्थेषु न दृश्यते। एवमेव पठन्ति। अस्तु अस्तु अस्तु, किन्तु तत्रापि सिद्धान्तं पश्य, तत्र सूक्ष्मता वेदान्तोपि अस्ति। ते केवलं वेदान्तं सर्वं ब्रह्म निर्गुणमिति उपदिशन्ति। एतदुपदिश आदौ सामान्यजनानां कृते ईश्वरस्य सर्वव्यापको भवति, एकस्मिन्नपि आविर्भवति तद्ब्रूहि। रूपं सर्वव्यापकम् अपरित्यजन् सर्वव्यापकम् अजहन् एकत्र विशेषतया आविर्भवति। तत्र सान्निध्यं करोति, तव आराधना, तव पूजां स्वीकरोति, आराधितो भवति। आराधनम् इत्युक्ते संतोषणम् इति आराधनम्। आराधनं मीन्स् प्लीसिङ्ग् ಎಂದರ್ಥ, ಪ್ರಾಪಿಸಿಯೇಷನ್, ಪ್ಲೀಸಿಂಗ್, ಸಂತೋಷಗೊಳಿಸುವುದು इति। आराधनमित्युक्ते सन्तोषणं। मम सन्तोषणं स्वीकृत्य, सन्तोषणमित्युक्ते उपचारः, सेवा, उपचार, सेवा, समर्पणादिकं, सेवा समर्पणं, स्तोत्रं, नमस्कारादिकम् एतत् सर्वम् उपचाराः। एतान् उपचारान् स्वीकृत्य माम् अनुगृहाण, तावत्पर्यन्तम् अत्र स्थिरो भव, प्रीत्या स्थिरो भव, न तु बलात्। ಅದು ನೋಡಿ, ಏತದುಚ್ಯತೆ, ಇದರಲ್ಲಿ ಫಿಲಾಸಫಿ ಇದೆ, ತತ್ವ ಇದೆ ನೋಡಿ. ಸರ್ವವ್ಯಾಪಕ ಸನ್ ಅಭಿವ್ಯನಕ್ತಿ, ಏಕತ್ರ ಅಭಿವ್ಯಕ್ತೋ ಭವತಿ ಅಭಿವ್ಯನಕ್ತಿ ಇತಿ. ಅತಯೇವ ಪ್ರಜಾಪತಿ ವ್ಯಷ್ಟಿಭಾವಃ ಸಮಷ್ಟಿಭಾವಂ ಅಭಿಮಾನಂ ಕರೋತಿ ಸಮಷ್ಟಿಭಾವೇನ, ತತ್ರ ವ್ಯಷ್ಟಿಭಾವೋಪಿ ಅಂಶತಃ ತಿಷ್ಠತಿ। समष्टिभावे हिरण्यगर्भे व्यष्टि अपि तिष्ठति। वैयक्तिककर्तृत्वभोक्तृत्वं न नश्यति सर्वथा। व्यक्तित्वं व्यष्टित्वं समष्टौ अन्तर्भवति। यथा इष्टिका, एका इष्टिका कुड्ये अन्तर्भवति, अन्यकुड्यानां साहाय्येन तत् दृढं भवति। एका इष्टिका यावत् पृथक् तिष्ठति तम् उत्थातुं शक्यते, उत्थापयितुं शक्यते, तत् किमुच्यते, आकुञ्चनं न किमपि उच्यते, ग्रहीतुं शक्यते। तत् शब्दः नायाति। आकर्षितुं शक्यते, ततः स्थानात् आकर्षितुं शक्यते। यदा एका इष्टिका अन्य इष्टिकैः संयोज्यते तदा तत् तेभ्यः पृथक् कर्तुं न शक्यते। कुतः? अन्येषां संयोगात्, अन्य इष्टिकाभिः संयोगात् बृहत् कुड्यरूपं धारयति, तदा एका इष्टिका पृथक् कर्तुम् आकर्षितुं न शक्यते। तथैव यदा व्यष्टिदेहेन्द्रियादयः समष्टिहिरण्यगर्भे संयुक्ताः भवन्ति, अहमपि मद्भावनापि अहं समष्टिरूपोऽहं यदा भवामि, समष्टिशक्तिः मयि आयाति। अत एव एकं देहम् अन्यः नाशयितुं न शक्नोति, समष्टिदेवताशक्तिः मयि आयाति अल्लवे। इदु पद्धति। किन्तु वेदान्ते व्यष्टिर्वा समष्टिर्वा उभयमपि अध्यस्तमेव। अत एव अध्यासं ज्ञानेन बाधित्वा इत्युक्ते तत्र समष्टिव्यष्टिरूपेण आत्मा नास्ति, आत्मा स्वस्वरूपे तिष्ठति अधिष्ठाने। अत्र तु कल्पिततया अहम् अत्र देहे भवामि, इन्द्रियेषु भवामि, इन्द्रियमनस्सु भवामि इति भ्रान्त्याम् अमन्यत। तत् मति इत्युक्ते बुद्धि, भ्रान्तिबुद्धिम् अपनयति विचारेण आत्मा सर्वव्यापकः, तत्रैव तिष्ठति, सर्वव्यापकः स्वतः सिद्धः। नामरूपाणां कल्पितत्वात् नामरूपेषु आत्मा न भवति, स्वस्वरूपे अधिष्ठानतया तिष्ठति, सुवर्णत्वेन तिष्ठति, न तु आभरणरूपं न धारयति। आभरणरूपेण अस्माभिर्दृश्यते, अस्माभिः पश्यते, वयं पश्यामः, किन्तु स्वयं तु सुवर्णरूपेणैव तिष्ठति इति ज्ञानम्। आभरणरूपं न धृतवान्, आभरणरूपं न धारयत्, न अधारयत्, किन्तु आभरणरूपेण प्रतीयमानोऽपि सुवर्णरूपं न त्यजति, सुवर्णरूपेणैव तिष्ठति इति यदा ज्ञानं जायते तत् ज्ञानम्। अत्र पश्य, ओके। सो अत्र किमुच्यते, ओषित्वा प्रतिबन्धकान् पाप्मनः सर्वान् पुरुषः प्रजापतिरभवत्। एवम् अन्योपि ज्ञानकर्मभावनानुष्ठानवन्निना, अन्योपि ज्ञानकर्म ಭಾವನಾ, ಇಲ್ಲಿ ಜ್ಞಾನಕರ್ಮ ಭಾವನಾನುಷ್ಠಾನ ಅಗ್ನಿನ, ಜ್ಞಾನಕರ್ಮ ಭಾವನಾ
भावना अग्निर्भवति। भावना ज्ञानम् अग्निशब्देन उच्यते सामान्यतया अग्नेः दाहकत्वात्। अत्र भावनामपि अग्निशब्देन वदन्ति भाष्यकाराः। अनेन भावनायामपि कश्चन प्रकाशो अस्ति। समष्टिप्रकाशः, समष्टौ किञ्चित् अवेर्नेस् अस्ति, चैतन्यांशो अस्ति। अत एव भावनावन्निना केवलं ज्ञानबलाद्वा वोषति। ज्ञानमित्युक्ते उपासनमत्र ಅಂದರೆ ಜ್ಞಾನಕರ್ಮ ಉಪಾಸನಾ ಅಗ್ನಿನ ಅಥವಾ ಕೇವಲ ಉಪಾಸನೇನ ಪುನಃ ಪುನಃ ವದತಿ ಜ್ಞಾನಕರ್ಮ ಸಮುಚ್ಚಯೇನಾಪಿ ಫಲಂ ಭವತಿ ಕೇವಲ ಉಪಾಸನೇನಾಪಿ ಬ್ರಹ್ಮಲೋಕಃ ಪ್ರಾಪ್ತುಂ ಶಕ್ಯತೆ ಅತ್ರ ಅತ ಏವ ಶೂದ್ರಾಣಾಂ ಯದ್ಯಪಿ ವೈದಿಕಕರ್ಮಸು ಅಧಿಕಾರೋ ನಾಸ್ತಿ ಸೇವಾಯಾಮ್ ಅಧಿಕಾರೋ ಅಸ್ತಿ ಕೇವಲ ಉಪಾಸನೆ ಅಧಿಕಾರೋ ಅಸ್ತಿ कर्मसु नास्ति अत एव यद्यपि वैदिककर्माणि नाचरन्ति केवलं भक्तिभावेन ते वैकुण्ठं प्राप्तुं शक्नुवन्ति तेषाम् अधिकारो अस्ति स्त्रीणामप्यस्ति अत एव धर्मः इत्युक्ते कर्मोपासनानि डाग्मा न भवन्ति ते विश्वासरूपा न भवन्ति आचरणरूपाः ते यदि आचरन्ति तत् साधनं भवति उपासनं तु साधनं तस्य फलं ब्रह्मलोकप्राप्तिः अथवा हिरण्यगर्भस्य प्राप्तिः किन्तु तेषां साधनं नास्ति विश्वास एव अस्ति विश्वासस्य प्रत्याम्नायः विकल्पो न भवति आल्टर्नेटिव् न भवति साधनस्य साधन विश्वासयोः भेदः कः अवगतं पूर्वमुक्तं किम् उक्तं चेत् पुनरपि न भवामि संस्कृते तत्र रेकार्ड् करोमि तत्र भवेत् विश्वासस्य विकल्पो कर्तुं न शक्यते यदि बुद्धादिभिः वा अथवा वेदे वा पुराणे वा वेदे एकं उपासनं वा कर्म वा उक्तं स्वर्गप्राप्तये किमपि कर्म उक्तं किन्तु तेनैव कर्मणा स्वर्गं प्राप्तुं शक्यते नान्येन मार्गेण इति नास्ति नियमः तेषां येषु विश्वासेनैव स्वर्गः प्राप्यते न अन्येन मार्गेण किन्तु अस्माभिरुच्यते वेदोक्तकर्माणि सोमयागादयः ये उक्ताः सर्वेपि सोमयागं कुर्युः स्वर्गप्राप्त्यर्थम् इति नास्ति नियमः कश्चन सोमयाजी भवति चेत् तस्य सेवयापि सोमयागफलं प्राप्यते अथवा साक्षात् भगवदाराधनेनापि सोमयागफलं प्राप्यते अत एव शूद्रादयो अपि केवल उपासनेन कुतः इति चेत् उपासनं तु साधने यदि अन्यसाधनमपि तमेव इन्द्रियनिग्रहाय मनोनिग्रहाय किमपि साधनमुक्तं भक्तिसाधनं यदि कश्चन योगसाधनम् आनयति यदि तेनापि साधनेन तदेव फलम् इन्द्रियनिग्रहः मनोनिग्रहः प्राप्तुं शक्यते चेत् कुर्मः आचरामः को दोषः न भक्त्या एव इन्द्रियनिग्रहः मनोनिग्रहः प्राप्तव्यः योगसाधनेन न कर्तव्यम् इति नियमः किं यथा कथञ्चित् इन्द्रियनिग्रहः प्राप्तव्यः भक्तिसाधनेन वा योगसाधनेन वा किमपि अन्यसाधनेन वा को दोषः अस्माकं नास्ति आग्रहः फलं प्राप्तव्यं तत् फलार्थं मार्गान्तरमस्ति चेत् अस्तु नाम अल्लवे तथा उच्यते अस्मत् शास्त्रे अत एव धर्मस्तु साधनं ಅವ್ರು ಬರ್ತಾನೋ ಏನೋಪ್ಪ ಡೋರ್ ನೀವು ಮುಚ್ಚಿಬಿಟ್ಟಿದ್ಯಾ ಅವ್ರು ಬರ್ತಾರೇನೋ ಜೋರಾಗಿ ಕೇಳಿಸಿ ಅಷ್ಟು ಕೇಳಿಸ್ತಿಲ್ಲ ನೋಡಿ ಅಷ್ಟೇ ಬೋಲ್ಟ್ ತೆಗಿ ಅಷ್ಟೇ ಸುಮ್ಮನೆ ಇರು ಅವ್ರಿಗೆ ಗೊತ್ತಾಗ್ತದೆ ಬಂದರೆ ರಾಮನೇ ಬರ್ತಾನೆ ಓಕೆ ಸೊ ಸಮಾಪಯಾಮಃ ಪಂಚನಿಮಿಷೇಷು ಸೊ ಧರ್ಮಸ್ತು ಸಾಧನरूपः डाग्मा साधनेन डाग्मायां साधन अत एव ते स्वकीय मते प्रवेशानन्तरं साधनं नास्ति तत्र मते प्रविष्टश्चेत् स्वर्गप्राप्तिः निश्चिता स्वर्गप्राप्तिर्निश्चिता यदा येषु मम रक्षकः इति विश्वासं करोति विश्वासमित्युक्ते मुखेन तत् प्रकटयति मुखेन प्रतिज्ञां करोति एवमहं विश्वसिमि तावत् मनसि विश्वासः मनसि सन्देहः जाते अपि यदा मुखेन प्रतिज्ञां करोति चेत् जायते इदेनप्पा तेन प्राप्तुं शक्यते किं तदपि वञ्चना मात्रं मनसि शुद्धिर्भवेत् शुद्धिर्विना कथं स्वर्गं प्राप्तुं न शक्यते अत एव तत् अन्धविश्वासः एव भवति अन्धविश्वासः एव
किन्तु अस्माकं साधनत्वात् विकल्पः साधनान्तरम् आनेतुं शक्यते। अत एव वैदिककर्मस्थाने पौराणिककर्माणि सन्ति, पौराणिककर्मस्थाने तान्त्रिककर्माणि सन्ति, अथवा तेषां कर्मणां स्थाने चण्डालानां सर्वकर्म बहिष्कृतः इति शास्त्रं वदति। तस्य शास्त्रोक्तकर्माणि न सन्ति, केवलं सेवामात्रं कुरु, हृदयगतभावना शुद्धभावनां कुरु, तथापि चण्डालोपि वैकुण्ठं प्राप्तुं शक्नोति। अयं पश्य, भेदं पश्य। ते मन्यन्ते अस्माकं सर्वेषां समानता अस्ति, युष्माकं नास्ति। को अर्थः? अविवेकिनां वचनं तत्, एवं किल? अविवेकिनां वचनं तत्। अस्तु, अत एव केवलं ज्ञानबलाद्वा ओषति, ओषति इत्युक्ते भस्मीकरोति। पश्य, औषधि ಇದೆಯಾ? ज्ञानबलाद्वा ओषति ಔಷಧಿ ಗುಣ ಅಪ್ಪ, ಔಷಧಿ ಇರಬೇಕು, ಔಷಧಿ ಹೇಗಾಗ್ತದೆ? ಇಲ್ಲಿ ನೋಡು, ಜ್ಞಾನಬಲಾದ್ವಾ ಔಷಧಿ ಸಂಧಿ ಮಾಡಿ ಔಷಧಿ ಮಾಡಿರ್ಬೋದು. ಔಷಧಿ ಆಗಲ್ಲವಪ್ಪ. ಸಿ ಭೂಕಿ ಭೋ ಆಗುತ್ತದಲ್ಲವೇ? ಭೂಕಿ ಭೋ, ಭೋ ಹೋಗಿ ಭವತಿ ಆಗುತ್ತದೆ. ಒಂದು ನಿಮಿಷ, ಉಷ್ಕಿ ಓಷ ಆಗುತ್ತದೆ ಅಷ್ಟೇ. ಜಿ ಜಯತಿ, ಉಷ್ ಓಷತಿ, ಔಷಧಿ ಆಗಲ್ಲವೇ? ಅನ್ಯ ಗ್ರಂಥಂ ಕೈಲಾಸಾಶ್ರಮ ಗ್ರಂಥಂ, ಕೈಲಾಸಾಶ್ರಮ ಇಲ್ಲಿಲ್ಲಪ್ಪ, ತೆಗೆದು ಬಿಟ್ಟಿದ್ದೆ, ಎಲ್ಲಿಟ್ಟಿದ್ದೇನೆ ನೆನಪಿಲ್ಲ. ಅಥವಾ ಅತ್ರ ಪಶ್ಯಾಮ. ಇಲ್ಲ, ಇಲ್ಲಿ ಅವರು ಪದಚ್ಛೇದ ಮಾಡಲ್ಲ. ಓಕೆ, ಅನಂತರಂ ಪಶ್ಯಾಮ. ಎಲ್ಲಿಟ್ಟಿದ್ದೇನೆ? ಇಲ್ಲಿದೆಯಪ್ಪ. ಇವರು ಸಂಧಿ ಮಾಡ್ತಾರಲ್ಲ ಅಮ್ಮ, ಸಂಧಿ ಮಾಡಿದರೆ ಗೊತ್ತಾಗಲ್ಲ ಅಪ್ಪ. 143 141 ಸೊ ಬಿಬೇಕ್ನೂ ಅಲ್ಲ, 141 1ನಲ್ಲಿ ಓಷಧಿ ಹವೈ. ಭಾಷ್ಯಭಾಗ 90, ಭಾಷ್ಯಭಾಗ 100, ಭಾಷ್ಯಭಾಗೋ 100. ಯಥಾಯಂ ಪ್ರಜಾಪತಿ ಮನ್ಯಾಪಿ ಜ್ಞಾನೇವಲಂ ಬಲಾದ್ವೌಷತಿ. ಸಿ ಜ್ಞಾನಬಲಾದ್ವಾ ಓಷತಿ, ಜ್ಞಾನಬಲಾದ್ವೌಷತಿ ವೃದ್ಧಿ ಸಂಧಿ. ಸಿ ವಾ ಇದೆಯಲ್ಲವೇ, ವಾ ದೀರ್ಘ, ವಾ ದೀರ್ಘ ಇದ್ದರೆ ಆಕಾರ ದೀರ್ಘ, ಅನಂತರಂ ಓಷತಿ, ತಟ್ ವೃದ್ಧಿ ಸಂಧ್ಯಾ ಔಷಧಿ ಭವತಿ. ಅದು ಸರಿಯಾಗಿ ಮಾಡಲಿಲ್ಲ, ಅದು ತಪ್ಪು. ಔಷಧಿ ಕರೆಕ್ಟ್, ಅಲ್ಲಿ ಔಷಧಿ ಹೇಳಿದ್ದಾರ, ಔಷಧಿ ಹೊಂದಲ್ಲಪ್ಪ. ಅವ್ರು ಯಾರು ಪ್ರೂಫ್ ರೀಡಿಂಗ್ ನೋಡಿ ಕರೆಕ್ಷನ್ ಮಾಡ್ತಿಲ್ಲ. ಅದು ಸುಮ್ಮನೆ ಓದಬಾರ್ದು, ಅರ್ಥ ಮಾಡಿಕೊಂಡು ಮಾಡಬೇಕು. ಪಾಠ ಹೇಳುವಾಗನೇ ಆಗುತ್ತೆ. ಸೊ ಅದು ನೋಡಿ, ಅತಯವ ಜ್ಞಾನಬಲಾದ್ವಾ ಓಷತಿ. ಓಷತಿ ಇತ್ಯುಕ್ತೆ ಭಸ್ಮೀಕರೋತಿ. ಹವೈ ಸ ತಂ, ಸಹ ಇತ್ಯುಕ್ತೆ ಉಪಾಸಕಃ ತಂ. ತಮ್ ಇತ್ಯುಕ್ತೆ ಕಂ అంటే ಯೋ ಅಸ್ಮಾತ್ ವಿದುಷಃ ಪೂರ್ವಃ ಪ್ರಥಮಃ ಪ್ರಜಾಪತಿ ಬುಭೂಷತಿ. ಯೋ ಪ್ರಥಮಃ ಪ್ರಜಾಪತಿ ಬುಭೂಷತಿ ಭವಿತುಮಿಚ್ಛತಿ. ಬುಭೂಷತಿ ಅಂದರೆ ಭವಿತುಮಿಚ್ಛತಿ, ತಮ್ ಇತ್ಯರ್ಥಃ. ತಮ್ ದರ್ಶಯತಿ ಯ ಏವಂ ವೇದ ಇತಿ. ತಮ್ ಕಃ ಕರೋತಿ ಯ ಏವಂ ವೇದ ಸಹ. ಸ ಅನ್ಯಃ ಯೋ ಪ್ರಥಮಃ ಭವಿತುಮಿಚ್ಛತಿ ತಮ್ ದಹತಿ. ತಮ್ ದಹತಿ ಇತ್ಯುಕ್ತೆ ತಮ್ ಪರಾಜಿತ್ಯ ಸ್ವಯಮೇವ ಅಗ್ರೆ ಗಚ್ಚತಿ ಇತ್ಯರ್ಥಃ. ತಮ್ ಪರಾಜಿತ್ಯ ಸ್ವಯಂ ಅಗ್ರೆ ಗಚ್ಚತಿ. ಸಾಮರ್ಥ್ಯಾತ್ ಜ್ಞಾನಭಾವನಾ ಪ್ರಕರ್ಷವಾನ್ ಅಂದರೆ ಜ್ಞಾನಭಾವನಾ ಪ್ರಕರ್ಷೋ ಅಸ್ತಿ ಇತಿ. ಪ್ರಕರ್ಷಃ ಇತ್ಯುಕ್ತೆ ಉತ್ಕೃಷ್ಟಃ. ಜ್ಞಾನಭಾವನಾ ಪ್ರಕರ್ಷಾತ್ ಏವಂ ಸಾಧಯಿತುಂ ಶಕ್ನೋತಿ. ಆಕ್ಷೇಪ, ನಾನು ಅನರ್ಥ, ಐ ಥಿಂಕ್ ಸಮಯ ಆಯ್ತಪ್ಪ, ಅವ್ರು ಕರೆಯುತ್ತಾರೆ, ನಾನು ಓಡಿ ಹೋಗಬೇಕಾಗ್ತದೆ. ನಾನು ಅನರ್ಥಾಯ ಪ್ರಜಾಪತ್ಯ ಪ್ರತಿಪಿತ್ಸ ಏವಂ ವಿಧ ಚೇತ್ ದಹ್ಯತೆ ನೈಷ ದೋಷ. ಜ್ಞಾನಭಾವನೋತ್ಕರ್ಷ ಭಾವಾತ್ ಪ್ರಥಮಂ ಪ್ರಾಜಾಪತ್ಯ ಭಾವಮಾತ್ರತ್ವಾತ್ ದಾಹಸ್ಯ. ದಾಹ ಇತ್ಯುಕ್ತೆ ಅನ್ಯಾಪೇಕ್ಷೆಯ ಸ್ವಸ್ಯ ಪೂರ್ವಪ್ರಾಪ್ತಿ ತಾವದೇವ. ತಸ್ಯ ಅಪೇಕ್ಷೆಯ ಅನ್ಯಸ್ಯ ಅಪೇಕ್ಷೆಯ ಅಯಂ ಪೂರ್ವಂ ತತ್ರ ಪ್ರಾಪ್ನೋತಿ ತಾವದೇವ. ದಾಹಸ್ಯ ಅರ್ಥಃ ತಾವದೇವ, ನತು ವಸ್ತುತಃ ದಾಹ. ಉತ್ಕೃಷ್ಟ ಸಾಧನಃ ಪ್ರಥಮ ಪ್ರಜಾಪತಿತ್ವಂ ಪ್ರಾಪ್ನುವನ್ ನ್ಯೂನ ಸಾಧನೋ ನ ಪ್ರಾಪ್ನೋತಿ ತಾವದೇವ ಅರ್ಥಃ ಇತಿ ಸತಂ ದಹತಿ ಇತ್ಯುಚ್ಯತೆ. ನ ಪುನಃ ಪ್ರತ್ಯಕ್ಷಂ ಉತ್ಕೃಷ್ಟ ಸಾಧನೇನ ಇತರೋ ದಹ್ಯತೆ. ಪ್ರತ್ಯಕ್ಷಂ ಇತ್ಯುಕ್ತೆ ಲಿಟ್ರಲಿ, ಅಕ್ಷರಶಃ ದಹ್ಯತೆ ಇತಿ ನಾರ್ಥಃ. ಓಕೆ. ಯಥಾ ಲೋಕೆ ಆಜಿಶ್ರುತಾಂ
ಯಹ ಪ್ರಥಮಂ ಆಜಿಂ ಉಪಸರ್ಪತಿ ತೇನ ಇತರೆ ದಗ್ಧ ಇವ ಉಪಹೃತ ಸಾಮರ್ಥ್ಯ ಭವಂತಿ ತದ್ವತ್. ಆಜಿಸೃತಂ ಅಂದರೆ ನೀನು ರನ್ನಿಂಗ್ ರೇಸ್ನಲ್ಲಿ ಆಜಿ ಇತ್ಯುಕ್ತೆ ತತ್ ಕಿಮುಚ್ಯತೆ ತತ್ ರೇಖಾ ಲೇಖಾಂ ಪ್ರಾಪ್ನೋತಿ ಲೇಖಾಂ ಸ್ಪೃಶತಿ ಯೋ ಅಥವಾ ಕಬಡ್ಡಿ ಆಟ, ಐ ಥಿಂಕ್ ಕಬಡ್ಡಿ ಆಟ ಆಗಬಹುದು ಇದು ಅನಿಸುತ್ತದೆ. ಆಜಿ ಇತ್ಯುಕ್ತೆ ರೇಖಾ. ಸಿ ತತ್ರ ಗತ್ವಾ ಯೋ ಪ್ರಥಮಂ ರೇಖಾಂ ಸ್ಪೃಶತಿ ವೇಗೇನ ಗತ್ವಾ ವೇಗೇನ ಕಿಮುಚ್ಯತೆ ತತ್ धावना प्रतियोगितायां यो अन्येभ्यः आदौ गत्वा तत् स्पृशति सः अन्यान् दहति इव उच्यते. तत् तादृशप्रयोगः शङ्कराचार्यकाले आसीत्. ನಾನು ತೆಲುಗಿನಲ್ಲಿ ತೆಲುಗಿನಲ್ಲಿ ಸತ್ತು ಹೋದ ಹೇಳ್ತೀವಿ. ಕಬಡ್ಡಿಯಲ್ಲಿ ಒಬ್ಬನು ಹೋದರೆ ಇಫ್ ಇಸ್ ಔಟ್ಗೂ ನಾವು ಸತ್ತು ಹೋದ ಹೇಳ್ತೀವಿ. ಸತ್ತು ಹೋದ ಅಂದರೆ ಡಜನ್ ಮೀನ್ ಹಿ ಡೈಸ್. ನಾವು ఆయన చచ్చిపోయాడు అంటారు. చచ్చిపోయాడు అంటే ఆటలో చచ్చిపోయాడు ಹಾಗೆ. ಸೊ ಔಟ್ ಅಂದರ್ಥ. ಬಟ್ ಔಟ್ ಆಗುತ್ತಾನೆ ಮತ್ತೆ ರಿಲೀವ್ ಆಗುತ್ತಾನೆ, ಮತ್ತೆ ಹಿ ಕಮ್ಸ್ ಬ್ಯಾಕ್ ಟು ಲೈಫ್ ಹಾಗೆ. ಬಿಕಾಸ್ ಅಪೋಸಿಟ್ ಪರ್ಸನ್ನಲ್ಲಿ ಅವರು ಔಟ್ ಆದರೆ ಈ ಪರ್ಸನ್ ವೇಕ್ಸ್ ಅಪ್ ಹಾಗೆ ಇರುತ್ತದೆ. ಓಕೆ. ಸೊ ದಗ್ಧ ಇವ ಅಪಹೃತ ಸಾಮರ್ಥ್ಯ ಭವಂತಿ ಇತಿ ತದ್ವತ್. ಈಗ ದ್ವಿತೀಯ ಮಂತ್ರ ಅನಂತರಂ ಪಶ್ಯಾಮಃ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಹರಿ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ ತತ್ಸತ್. ಅಮ್ಮಯ್ಯ.